श्रीगुरुभ्यो नमः। नमः सर्वेभ्यः। टीम त्रयी यूट्यूब चैनल प्रति सर्वेषां स्वागतम्। वीरदेवते ते गरुडध्वजभामिनीति शाकम्भरीति शशिशेखरवल्लभेति सृष्टिस्थितिप्रलयकेलिषु संस्थितायै तस्यै नमस्त्रिभुवनैकगुरोस्तरुण्यै। सर्वेभ्यः नवरात्रपर्वणः शुभाशयः। भारतीय परंपरायां प्रतिसंवत्सरं चतुर्वारं नवरात्रपर्वणः आचरणं कुर्मः। यथा शरन्नवरात्रं, माघनवरात्रं, आषाढनवरात्रं, चैत्रनवरात्रम् इति। अत्र नवरात्रद्वयं गुप्तम् इत्येव व्यवस्थितं दृश्यते। तथा च शरत्काले आश्वयुजमासे अस्मिन् प्रशस्ते काले आद्येषु 9 दिनेषु याः निशाः सन्ति एतासु देव्याः आराधनं सम्प्रदाये प्रसिद्धम्। भगवती माता दुर्गा नित्यमपि एकैकस्मिन् स्वरूपे विशिष्टे स्वरूपे अवतीर्य भक्तान् अनुगृह्णाति। तस्याश्च महिमा अपार। अतः यद्यपि तस्याः माहात्म्यम् अखण्डतया कोऽपि वर्णयितुं न समर्थः, तथापि अस्माकं पुराणेषु वाङ्मयेषु विशालतया देव्याः वर्णनम् अवलोकयितुं शक्नुमः। तदनुगतरीत्या यथाशक्ति नित्यं वयं तस्याः विशिष्टं स्वरूपम् अवगच्छन्तः ताम् आराधयामः। सा च सर्वैः आराधिता सुप्रीता सती सर्वान् अनुगृह्णातु इति प्रार्थना। 9 दिनेषु दुर्गायाः 9 स्वरूपाणि सम्पूज्यन्ते। तेषु स्वरूपेषु पुराणमूलभेदेन स्वरूपविशेषाः सम्भवन्त्येव। येषु परस्परं भेदं वयं कदाचित् अवलोकयामः। तेषु स्वरूपेषु 9 दुर्गाणां नामानि एवं कीर्त्यन्ते। प्रथमं शैलपुत्री च, द्वितीयं ब्रह्मचारिणी, तृतीयं चन्द्रघण्टेति, कूष्माण्डेति चतुर्थकं, पंचमं स्कन्दमातेति, षष्ठं कात्यायनीति च, सप्तमं कालरात्रीति, महागौरीति चाष्टमम्, नवमं सिद्धिदात्री च। नवदुर्गाः प्रकीर्तिताः। उक्तान्येतानि नामानि ब्रह्मणैव महात्मना। इत्येवं 9 दिनेषु देव्याः 9 रूपाणि प्रथितानि सन्ति। समानतया अन्यान्यपि नामानि ख्यातानि। यथा प्रथमं स्वरूपं योगनिद्रा इति, द्वितीयं देवजाता इत्युच्यते, तृतीयं महिषमर्दिनी, चतुर्थं स्वरूपं शैलजा, पंचमं तावत् धूम्रः, षष्ठं स्वरूपं चण्डमुण्डः, सप्तमं रक्तबीजः, अष्टमं निशुम्भः, एवम् अन्तिमं 9मं च स्वरूपं शुम्भः इति। इत्येवं दुष्टानां संहारपूर्वकम् अन्ततः शिष्टानां परिरक्षणपूर्वकं भक्तानाम् अभीष्टं पूरयति भगवती दुर्गा। श्वः आरभ्य एकैकं स्वरूपं कथानुसारेण अवगच्छन्तः देवीम् आराधयामः। देव्याः अनुग्रहः सर्वान् त्रैशीष्ट इत्याशासे। जय भारती, जय त्रयी। पुनर्मिलामः।